हरि ओम। हरि ओम। ध्वनि श्रूयते? ध्वनि श्रूयते? हरि ओम। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारञ्च प्रणतोस्मि मुनित्रयम्। परमादरणीयाः अस्य कार्यक्रमस्य मुख्याः महान्तः वैयाकरणाः श्रीमन्तः प्रोफेसर् उमाकान्त पाण्डेय महोदयाः, संयोजकाः डॉक्टर राजकुमार महोदयाः, अनेके अत्र सम्बद्धाः विद्वांसः, छात्राः, मित्रकल्पाः, छात्राः, अन्येपि यथासम्भवम् अत्र समुपस्थिताः श्रोतारः, सर्वान् अभिवाद्य किञ्चित् वक्तुम् उपक्रमे। इयं व्याख्यानमाला या प्रचलति सा प्रातः स्मरणीयानां पूज्य गुरुचरणानां श्री प्रोफेसर राम मनोहर मिश्र महोदयानां स्मृतौ प्रचलति। ते महान्तः विद्वांसः इति भवन्तः सर्वे जानन्ति। मयापि तेभ्यः प्रौढमनोरमा शब्दरत्नसहिता अधीता, अथ च परिभाषेन्दुशेखरस्य कश्चन भागः भूतिसहितः अधीतः। अतः सर्वप्रथमं पूज्यपादानां गुरुचरणानां प्रातःस्मरणीयानां अहं स्मरणं तु करोम्येव, तेभ्यः सनमन श्रद्धांजलयः मया दीयन्ते। यतो हि पूज्य गुरुचरणानां या अध्यापन शैली आसीत् तादृशी सरला स्पष्टा विषयस्फुरण समर्था शैली प्रायः दुर्लभा भवति। अत्यन्तं सरला शैली तेषाम् अध्यापनस्य आसीत्। अस्तु, धन्यवादाः भवद्भ्यः सर्वेभ्योऽपि यत् तेषां पूज्यगुरुचरणानां स्मृतौ एषा व्याख्यानमाला समायोजिता विद्यते। एवमेव अग्रेपि अनेके कार्यक्रमाः स्युः इति कामये। वस्तुतः अदृष्टवशात् अस्माकं समयः इदानीम् अत्यन्तं प्रतिकूलः प्रचलति। किञ्चित् वक्तुं समीहः न भवति, तादृशी स्थितिः समागता वर्तते। अध्ययनाध्यापनादिकं तु बाधितमिव जातं विद्यते। तथापि अस्माकम् अग्रजानां श्रद्धेयानां श्री पाण्डेयमहोदयानाम् आदेशः यत् कामपि परिभाषामधिकृत्य किञ्चित् वक्तव्यम् इति। अतः तेषाम् आदेशं शिरसा स्वीकृत्य किञ्चित् प्रवचामि। भवन्तः जानन्ति यत् एका परिभाषा वर्तते प्रत्ययग्रहणे यस्मात् स विहितः तदादेः तदन्तस्य च ग्रहणम्। एषा परिभाषा प्रत्ययग्रहण विषये अर्थात प्रत्ययमात्रबोधक पदघटिते सूत्रे तदादिपदम् उपस्थापयति। अनया परिभाषया तदादिपदम् उपस्थाप्यते। एषा परिभाषा
यस्मात् प्रत्यय विधि इति सूत्रेण ज्ञाप्यते तत्र सूत्रे योगविभागं कृत्वा प्रत्यय इत्यत्र गृह्यमाणे इति संयोज्य तदादि तत्र उपतिष्ठते इति संयोज्य च एकं वाक्यं भवति यत् प्रत्यय गृह्यमाणे तदादि उपतिष्ठते। तदादित्यस्य अर्थः सः आदिः यस्य समुदायस्य शब्दस्वरूपस्य वा। अत्र तत्पदेन किं गृह्येत इति चेदुच्यते यस्मात् प्रत्यय विधि, अर्थात यस्मात् शब्दस्वरूपात् प्रकृतिरूपात् प्रत्यय विधानं भवति, प्रत्ययः संजातः वर्तते, सः प्रकृतिरूपः शब्दः एव तत्पदेन गृह्यते। तथा च अनया परिभाषया प्रत्ययमात्र बोधक पद घटिते शास्त्रे सूत्रे तदादि इति पदम उपस्थाप्यते। उपस्थितं च तदादि शब्दस्वरूपं तदादि इति पदम विशेष्यं भवति, प्रत्ययः तद्विशेषणं भवति। अतः येन विधि इत्यनेन तदन्त विधि अपि जायते, अर्थात् तदन्तांश लाभोपि भवति। तथा च परिभाषायाः सामान्यार्थः भवति यत् प्रत्यय मात्र बोधक पद घटिते शास्त्रे प्रत्यांत तदादि, प्रत्यांत तदादि प्रत्यय ग्रहणं यत्रापि भवति तत्र तदादेः तदन्तस्य प्रत्यांत तदादेः तदन्तस्य च ग्रहणं भवति इति अयं भावः। प्रत्यांतदादि प्रत्यांतदादित्यस्य तात्पर्यं प्रत्ययः अन्ते अन्तः चर्मावयवः यस्य समुदायस्य सः तदादित्यस्य अभिप्रायः प्रकृतिः आदिः प्रथमावयवः चर्मावयवः यस्य, अर्थात् यस्य समुदायस्य आद्यावयवः प्रकृतिः वर्तते, चर्मावयवः प्रत्ययः वर्तते, एतादृशः समुदायः प्रत्यांतदादिपदबुद्ध्या भवति। तथा च प्रत्यय बोधक पद घटिते शास्त्रे प्रत्यांत तदादेः ग्रहणं बोध्यम् इति तात्पर्यं परिभाषायाः। अस्याः परिभाषायाः अपवादभूताः अनेकाः परिभाषाः वर्तन्ते। तासु एका परिभाषा वर्तते स्त्री प्रत्यये चानुपसर्जने न, अर्थात स्त्री प्रत्यये अनुपसर्जने तदादि विशेषक तदन्त विधिर् न भवति इति। इदानीं मया एनां परिभाषाम् अधिकृत्य किञ्चित् उच्यते। प्रत्ययग्रहण परिभाषायाः अपवाद परिभाषा भवति स्त्री प्रत्यये तदादि स्त्री प्रत्यये चोपसर्जने चानुपसर्जने न। स्त्री प्रत्यये चानुपसर्जने न इति परिभाषायाः अवतरणं लिखति नागेशभट्टः। ननु एवं परमकारीशगन्धी पुत्र इत्यत्र इव अतिकारीशगन्ध्या पुत्र इत्यत्र श्यङः संप्रसारणं पुत्रपत्योः रीति स्यात्। अत आह स्त्री प्रत्यये चानुपसर्जने न इति। अयं भावः परमकारीशगन्धी पुत्रः इत्यत्र यथा संप्रसारणं भवति वर्तते तथैव अतिकारीशगन्ध्या पुत्रः इत्यत्रापि संप्रसारणं स्यात्। अस्य वाक्यस्य अर्थः अस्माभिः ज्ञास्यते। ततः पूर्वम् अनयोः उभयोः प्रयोगयोः शब्दयोः प्रक्रिया अस्माभिः ज्ञातव्या। परमकारीशगन्धी पुत्रः इति पदं वर्तते, वाक्यं वर्तते। अस्य व्युत्पत्तिः भवति करीशस्य गन्धः करीशगन्धः, करीशगन्धः इव गन्धो यस्य सः करीशगन्धी। करीशगन्धेः अपत्यं स्त्री कारीशगन्ध्या।
कारिषगन्ध्या इत्यत्र तस्यापत्यमित्यन्य अण् प्रत्ययः भवति, तत् स्थाने श्यङ् भवति। पुनः यङश्चापित्यनेन चाप् प्रत्ययः भवति, तेन कारिषगन्ध्या इति पदं निष्पद्यते, निष्पन्नं भवति। कारिषगन्ध्या इति पदं यदा निष्पन्नं तदनन्तरं परमाचासौ कारिषगन्ध्या परमकारिषगन्ध्या इति रूपं भवति। अनन्तरं पुत्रेण सह, पुत्रपदेन सह षष्ठीसमासः क्रियते। परमकारिषगन्ध्यायाः पुत्रः परमकारिषगन्धी पुत्रः। अत्र प्रक्रियावाक्ये परमकारिषगन्ध्या ङस् पुत्रसु इत्यवस्थायां समासे जाते विभक्ति लुकी च जाते परमकारिषगन्ध्या पुत्र इत्यत्र पुत्ररूपे उत्तरपदे शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रेण स्यङः सम्प्रसारणं भवति। सम्प्रसारणेन च यकारस्य स्थाने इकारः पूर्वरूपं दीर्घः एवं परमकारिषगन्धी इति रूपं जायते। पुत्रशब्दः अपि संयुक्तः भवति, अनन्तरं समुदायात् विभक्तिरायाति, परमकारिषगन्धी पुत्रः इति रूपं सिद्ध्यति। शङ्का इयं वर्तते, यथा परमकारिषगन्धी पुत्रः इत्यत्र श्यङः सम्प्रसारणं जातं वर्तते, तथैव अतिकारिषगन्ध्या पुत्रः अत्रापि श्यङ् दृश्यते, अत्रापि सम्प्रसारणं भवेत्। अत्रापि श्यङ् दृश्यते, अस्यापि प्रक्रिया भवति ज्ञायतां। यत् कारिषगन्ध्या इति पदं पूर्ववत् निर्मीयते, करिषस्य गन्धः करिषगन्ध्यः, करिषगन्धा इव गन्धः यस्य करिषगन्धी तस्य अपत्यं स्त्री कारिषगन्ध्या। कारिषगन्ध्याम् अतिक्रान्ता इति अतिकारिषगन्ध्या, तस्याः पुत्रः अतिकारिषगन्ध्या पुत्रः। तर्हि यथा परमकारिषगन्धी पुत्रः इत्यत्र कारिषगन्ध्या घटकस्य श्यङः, श्यङ् घटकस्य यकारस्य स्थाने सम्प्रसारणं जातं विद्यते, तथैव अतिकारिषगन्ध्या घटकश्यङः स्थानेपि सम्प्रसारणं स्यात्। अत्रापि पुत्रपदम् उत्तरपदं वर्तते, ततः परतः, तस्य परतः तस्मिन् पदे परतः अत्रापि सम्प्रसारणं भवेत्। कथं न भवति इति प्रश्नः। तर्हि परिभाषा आयाति स्त्रीप्रत्यये चानुपसर्जने न, अर्थात् अनुपसर्जने स्त्रीप्रत्यये तदादिविशेषक तदन्त्यविधिर्न भवति इति तात्पर्यम्। अयं भावः वर्तते। यत्रापि स्त्रीप्रत्ययः अनुपसर्जनं भवति, अनुपसर्जनभूतः भवति, तत्र तदादिविशेषक तदन्त्यविधिर्न भवति। अत्र परमकारिषगन्धी पुत्रः इत्यत्र स्त्रीप्रत्ययः यः श्यङ् वर्तते, सः प्रत्ययः अनुपसर्जनं वर्तते, अनुपसर्जनभूतः प्रत्ययः वर्तते। कथं तर्हि उच्यते, परमकारिषगन्धी पुत्रः इत्यत्र परमाचासो कारिषगन्ध्या इति कर्मधारय समासः वर्तते। तत्पुरुषभेदः कर्मधारयः उत्तरपदार्थस्य प्राधान्यम्। अतः अत्र स्त्रीप्रत्ययः श्यङ् प्रधानभूतः वर्तते। अतः अस्मिन् प्रयोगे, अस्मिन् वाक्ये, अस्मिन् लक्ष्ये
अथवा अत्र अस्याः परिभाषायाः प्रवृत्तिर्न भविष्यति। प्रवृत्तिर्न कस्याः परिभाषायाः इत्युक्ते तदादि विशेषक तदंत विधि संपादिकायाः परिभाषायाः प्रवृत्ति न भवति, एषा परिभाषा प्रवर्तते। तथा च तत्र तदादि विशेषक तदंत विधेः निषेधं करोति एषा परिभाषा। यदि निषेधं करोति तदा अर्थः तदा अत्र निषेधात् अत्र संपूर्णस्यापि समुदायस्य संगन्तत्वं स्वीकृत्य संप्रसारणं भवति। अतिकारिषगन्ध्या पुत्रः इत्यत्र संग प्रत्ययः अनुपसर्जनभूतः नास्ति, उपसर्जनभूतः वर्तते। यतोहि अतिकारिषगन्ध्याम् अतिक्रान्ता अतिकारिषगन्ध्या इति प्रयोगः वर्तते। तस्य वाक्यस्य प्रयोगस्य अर्थः वर्तते कारिषगन्ध्या कर्मकातिक्रमणकर्त्री। तर्हि तत्र अतिपदार्थः अतिक्रमणकर्त्री इत्याकारकः इत्येष पदार्थः वर्तते। यः स पदार्थः विशेषभूतः वर्तते। तस्य पदार्थस्य विशेषणतया विशेषणभूतं वर्तते। तस्य पदार्थस्य विशेषणं वर्तते कारिषगन्ध्या इति। अतः अत्र स्त्रीप्रत्ययः अनुपसर्जनभूतः नास्ति, उपसर्जनभूतः वर्तते। स्त्रीप्रत्ययस्य अनुपसर्जनत्वाभावात् अत्र एषा परिभाषा, एषा इत्युक्ते स्त्रीप्रत्यय च अनुपसर्जनति परिभाषा न प्रवर्तते। अतः तदादि तदन्त विधिर्जायते, तेन अर्थः भवति संगन्त तदादि घटकस्य स्यङः संप्रसारणं स्यादिति। तर्हि अतिकारिषगन्ध्या इत्यत्र संगन्त तदादि वर्तते। संगन्त तदादि शब्दस्वरूपं वर्तते कारिषगन्ध्या, तच्च पूर्वपदं नास्ति। अथ च यत् पूर्वपदं वर्तते, यतोहि एतदपि ध्यातव्यं भवद्भिः, यतोहि उत्तरपदाधिकारे इदं सूत्रं वर्तते संगसंप्रसारणं इति सूत्रम्। अतः उत्तरपदेन पूर्वपदस्य आक्षेपः भवति, तदेव पूर्वपदं विशेष्यं भवति। पूर्वपरिभाषया तदादित्वमात्रमत्र उपस्थाप्यते। तथा च तदादित्वविशिष्टस्यङन्तं यत् पूर्वपदं तद्घटकस्य स्यङः संप्रसारणं स्यादिति अर्थः लभ्यते। तदनुसारम् अत्र अतिकारिषगन्ध्या इत्यत्र लक्ष्ये स्यङन्त तदादित्वविशिष्टस्यङन्तं पूर्वपदं नास्ति। यतोहि पूर्वपदं वर्तते अतिकारिषगन्ध्या इति। यत् पूर्वपदं वर्तते अतिकारिषगन्ध्या इति तत्पदं स्यङन्त तदादित्वविशिष्टस्यङन्तं नास्ति। यच्च तदादित्वविशिष्टं स्यङन्तं वर्तते, तदादित्वविशिष्टस्यङन्तं वर्तते, तत्पूर्वपदं नास्ति। अतः अत्र संप्रसारणं न प्रवर्तते इति। इत्थम् अस्याः परिभाषायाः सामान्यः अर्थः अयमेव वर्तते यत् यत्रापि उपसर्जन अनुपसर्जनभूतः स्त्रीप्रत्ययः तत्र अनुपसर्ज तत्र तदादिविशेषक तदन्तविधिर्न भवति इति। अस्तु, परिभाषायाः सामान्यः अर्थः भवद्भिः अवगतो वर्तते। इदानीम् अवतरणविषये अनेके पक्षाः उपस्थिताः भवन्ति। भूतिटीकायां भूतितिलके अवतरणम् इमां परिभाषां च आश्रित्य प्रायः 4 पक्षाः उपस्थापिताः सन्ति। तेषु 4 पक्षेषु यथा संभवं, यथा स्मृति, यथोपलब्धसमयञ्च किञ्चित् तावत् प्रथमपक्षमधिकृत्य किञ्चित् उच्यते। तत्र प्रश्नः अयं भवति अवतरणविषये यत् अस्याः परिभाषायाः यद् अवतरणं प्रदत्तं नागेशभट्टेन
तद अवतरणं कथं संगच्छताम्। कथम इति चेत् अत्र पूर्वं विचारणीयम्। श्यङः सम्प्रसारणम् उत्तरपत्योस्तत्पुरुषेति सूत्रम् उत्तरपदाधिकारे वर्तते। तथा च उत्तरपदे इत्यनेन पूर्वपदमपि अस्ति इति ज्ञायते। यतोहि पूर्वपदं न स्यात् तथा उत्तरपदमपि न स्यात्। अतः उत्तरपदेन पूर्वपदस्य आक्षेपः भवति। आक्षिप्यमाणं पूर्वपदं विशेष्यं भवति। तद् अत्र यदि विशेष्यं वर्तते तर्हि पूर्वं या परिभाषा वर्तते अस्य उत्सर्गभूता परिभाषा प्रत्ययग्रहणे यस्मात् विहिता इति परिभाषा तत्र उक्तं वर्तते यत् तदादि विशेषक तदन्त विधिर्भवति। तदादि शब्दस्वरूपं यद् उपस्थितं भवति तद् विशेष्यं भवति। कदा विशेष्यान्तरासत्वे अन्यत् विशेष्यं यदि न भवति तदादि उपस्थितं तदादि शब्दम् एव तदादि शब्दस्वरूपम् एव विशेष्यं भवति। तथा च तदादि शब्दस्वरूपं विशेष्यं भवति। तदेव विशेष्यं मत्वा तदन्त विधिर्जायते। पूर्व तदार्थः जायते संगन्त तदादित्व विशिष्ट संगन्त यत् संगन्तं। हरि ओम। ध्वनि श्रूयते वा? ध्वनि श्रूयते वा? ध्वनिरायाति वा? हो श्रूयते। अस्तु। तदा सूत्रार्थः परिभाषार्थः तर्हि उत्तरपदे इत्यस्य अधिकारे पूर्वपदसाक्षेपः भवति। तदा अर्थः भवति तदादित्वविशिष्टसंगन्तं यत् पूर्वपदं तद् घटकः यः स्यङ् तस्य संप्रसारणं स्यात् उत्तरपदे परतः इति। तर्हि विचार्यताम्। परमकारीशगन्धी पुत्रः इत्यत्र पूर्वपदं वर्तते परमकारीशगन्ध्या इति पूर्वपदं वर्तते। अत्रापि अर्थः भविष्यति यत् संगन्त तदादित्व विशिष्ट संगन्तं यत् पूर्वपदं तदवयवस्य श्यङः संप्रसारणं स्यादिति। तदा परमकारीशगन्धी पुत्रः इत्यत्र यत् पूर्वपदं वर्तते परमकारीशगन्ध्या इति तत् तदादित्व विशिष्ट संगन्तं नास्ति। अर्थात संगन्त तदादि रूपं नास्ति। यतोहि कारीशगन्धि शब्दात् श्यङ् प्रत्ययः श्यङ् इत्युक्ते अळस्थाने श्यङ् इति प्रत्ययः जातः वर्तते। अतः कारीशगन्ध्या इति यः समुदायः वर्तते स समुदायः स्यङन्त तदादिः वर्तते। किन्तु कारीशगन्ध्या एतावन् मात्रं यद्वर्तते शब्दस्वरूपं तत् शब्दस्वरूपं पूर्वपदं नास्ति। यच्च पूर्वपदं वर्तते परमकारीशगन्ध्या इति तत् तदादित्व विशिष्ट संगन्तं अर्थात संगन्त तदादि रूपं नास्ति। अतः संगन्त तदादित्वाभावात् परमकारीशगन्ध्या इत्यस्य संप्रसारणं नैव प्राप्तम्। अवगतं न वा? यतोहि संप्रसारणं तत्रैव स्यात् यत्र संगन्त तदादि भवेत्। संगन्त तदादि रूपं पूर्वपदं भवेत्। अत्र पुत्र शब्दे परे यत् पूर्वपदं वर्तते तत् पूर्वपदं परमकारीशगन्ध्या इत्याकारकं वर्तते। परमकारीशगन्ध्या इत्यत्र
यत् पूर्वपदमिदं वर्तते कारिष्गन्ध्या इति परमकारिष्गन्ध्या इति पूर्वपदं तच्च पूर्वपदं शङन्त तदादिरूपं नास्ति। यत् शङन्त तदादिरूपं वर्तते कारिष्गन्ध्या तावन्मात्रं पूर्वपदं नास्ति। अतः शङन्त तदादित्व विशिष्ट शङन्त पूर्वपदत्वाभावात् परमकारिष्गन्धी पुत्रः इत्यत्र गन्ध्या घटकयकारस्य स्थाने शङ इत्यस्य स्थाने संप्रसारणं प्राप्तम् एव नास्ति न प्राप्तम्। यदि परमकारिष्गन्धी पुत्रः इत्यत्र एव संप्रसारणं न प्राप्तं तदा अत्र इव तत्रापि संप्रसारणं स्यात्। तत्र कुत्र अतिकारिष्गन्ध्या पुत्रः इत्यत्रापि संप्रसारणं स्यात् इति कथम् आशङ्क्यते इति प्रश्नः। यतोहि यदा परमकारिष्गन्धी पुत्रः इत्यत्र संप्रसारणं स्यात् अत्र अतिकारिष्गन्ध्या पुत्रः इत्यत्र संप्रसारणं न स्यात् तदा प्रश्नः भवितुमर्हति। किन्तु परमकारिष्गन्धी पुत्रः इत्यत्रैव संप्रसारणं नास्ति प्राप्तम्। यदि अत्रैव संप्रसारणं प्राप्तं नास्ति तदा अत्रैव तत्र इत्युक्ते अतिकारिष्गन्ध्या इत्यत्र संप्रसारणं कथं प्राप्तं कथं स्यात् प्राप्तिरेव नास्ति संप्रसारणस्य। कथम अवतरणिका ईदृशी प्रस्तूयते तर्हि उच्यते प्रथमपक्षः भूत्यां प्रथमपक्षः उच्यते यत् अत्र यः इव शब्दः वर्तते परमकारिष्गन्धी पुत्र इत्यत्र इव अत्र यः इव शब्दः वर्तते स इव शब्दः अतिकारिष्गन्ध्या पुत्रः इत्युत्तरं योजनीयः। अर्थात इव शब्दस्य अन्वयः परमकारिष्गन्धी पुत्रः इत्यत्र न कर्तव्यः अपितु अतिकारिष्गन्ध्या पुत्रः अत्र इव शब्दः योजनीयः। तथा च वाक्यं सम्पन्नं भवति अतिकारिष्गन्ध्या पुत्रः इव परमकारिष्गन्धी पुत्रः इत्यत्र संप्रसारणं स्यात् इति। अर्थात वाक्यार्थः जातः यत् यथा अतिकारिष्गन्ध्या पुत्रः इत्यत्र यथा संप्रसारणं भवति वर्तते तथैव परमकारिष्गन्धी पुत्रः इत्यत्रापि संप्रसारणं स्यात् कथं न भवति इति। अत्र प्रश्नः जायते यत् अतिकारिष्गन्ध्या पुत्रः इत्यत्र तु संप्रसारणम् अस्त्येव न अथ च परमकारिष्गन्धी पुत्रः इत्यत्र संप्रसारणं दृश्यते। अवतरणस्य अर्थः जायते इव शब्दस्य यदा अतिकारिष्गन्ध्या पुत्रः इत्यत्र योजना क्रियते तदा वाक्यार्थः जायते यत् अतिकारिष्गन्ध्या पुत्रः इत्यत्र यथा संप्रसारणं जातं भवति वा तद्वत् अत्रापि संप्रसारणं स्यात् परमकारिष्गन्धी पुत्रः इत्यत्रापि संप्रसारणं स्यात् इति। किन्तु वस्तुतः यदि विचारः क्रियते तर्हि अतिकारिष्गन्ध्या पुत्रः इत्यत्र तु संप्रसारणमेव नास्ति। तर्हि कथं संगतं स्यादिदं वाक्यमिदं कथनं वा यदि अत्र यथा संप्रसारणं जातं वर्तते तथैव तत्रापि संप्रसारणं भवेदिति। तर्हि उच्यते यत् सम्बन्धाः अनेके भवन्ति अनेकविधाः सम्बन्धाः वर्तन्ते तेषु एकः सम्बन्धः भवति स्वप्रतियोगिका भाववत्व सम्बन्धः। स्वप्रतियोगिका भाववत्व सम्बन्धः स्वभावत्व सम्बन्धः अव्याप्यत्व सम्बन्धो वा। अस्य सम्बन्धस्य अयमभिप्रायः वर्तते यत् यत्र वस्तु न भवति तत्र तस्य वस्तुनः अभावः भवति किन्तु अभावाधिकरणेपि वस्तुनः आधेयता आनीयते। अर्थात यत्र घटः नास्ति यत्र घटाभावः वर्तते घटः नास्ति तत्रापि
स्वप्रतियोगिका भाववत्व संबंधेन घटः तिष्ठति। स्वं प्रतियोगित्वेन विवक्षितः यथात्र घटः। घटः प्रतियोगी यस्य भावस्य सः घटप्रतियोगिका भावः। घटप्रतियोगिका भावान् यः कश्चन तत्र स्वप्रतियोगिका भावत्व संबंधेन स्वं तिष्ठति, प्रतियोगी तिष्ठति। अर्थात घटाभाववती भूतले स्वरूप संबंधेन घटाभाव संयोगेन तत्र घटः तिष्ठति। भवन्तः तत्सर्वं जानन्ति। संयोगेन घटः अस्ति तत्र तु संयोगेन घटाभावः न स्थातुं शक्नोति। किन्तु यत्र घटाभावः वर्तते घटः नास्ति तत्रापि स्वभाववत्व संबंधेन स्वप्रतियोगिका भाववत्व संबंधेन घटः अस्ति इति व्यवहारः भवति। यथा मरुभूमौ जलं न भवति इति सर्वे जानन्ति। क्वचित् स्थले जलं नास्ति। यदि जलं नास्ति तर्हि कश्चित् पृच्छति भोः अत्र जलम् अस्ति? तर्हि सः उत्तरयति यत् वक्रोक्तया उत्तरयति यत् अत्र मरुवत् जलं वर्तते। मरुवत् जलं वर्तते इति व्यवहारः भवति। अत्र मरुवत् जलं वर्तते। मरुवत् जलं वर्तते इत्यस्य अभिप्रायः यथा मरौ जलं वर्तते तथैव अत्रापि जलं वर्तते। मरुवत् जलम् इत्यस्य अर्थः यथा मरुभूमौ मरुनाम म्रियन्ते जनाः यत्र जलाद्यभावात् तर्हि मरुः तत्र जलं न भवति सर्वे जानन्ति। किन्तु वाक्यव्यवहारः भवति यथा मरौ जलं वर्तते तथैव अत्रापि जलं वर्तते। अर्थात मरुवत् जलं वर्तते। अत्र मरुवत् जलं वर्तते इत्युच्यते। किन्तु भवन्तः जानन्ति अस्य आशयः अभिप्रायः अयमेव वर्तते यत् यथा मरौ जलं नास्ति तथैव अत्रापि जलं नास्ति। अयमेव अभिप्रायः। किन्तु वाक्यम् एव न उच्यते। वाक्यम् उच्यते मरुवत् जलम् अस्ति। जलं यत्र नास्ति तत्र उच्यते मरुवत् जलम् अस्ति। अभिप्रायः अयमेव यथा मरौ जलं नास्ति तथैव अत्रापि जलं नास्ति इति। एवं व्यवहारः भवति। तर्हि मरुवत् जलम् अस्ति अत्र। तर्हि अत्र जलम् अस्ति तर्हि केन सम्बन्धेन अत्र जलम् अस्ति? व्यवहारस्तु भवति। कश्चित् मूर्खः वर्तते तस्य पुत्रः अपि मूर्खः वर्तते। तद्विषये कश्चित् अन्यः पृच्छति अयं जनः कीदृशः? तर्हि अन्यः कश्चित् सङ्केतयति पितृवत् अयं पण्डितः। पितृवत् अयं पण्डितः इति कथनस्य अभिप्रायः वर्तते यथा अस्य पिता मूर्खः अपण्डितः तथैव अस्य पुत्रः अपि अपण्डितः मूर्खः वर्तते। किन्तु पितृवत् मूर्खः इति नोक्तं, पितृवत् पण्डितः इत्यपि पितृवत् अपण्डितः इत्यपि नोक्तं। किमुक्तं? यत् पितृवत् पण्डितः इति। पिता मूर्खः वर्तते, पुत्रोपि मूर्खः, तर्हि उच्यते पितृवत् पण्डितः। अर्थात् यथा पिता पण्डितः नास्ति तथैव अयमपि पण्डितः नास्त्येव। अयमेव अर्थः अभिप्रेतो वर्तते। किन्तु वक्रोक्तया यद् वाक्यम् उक्तं तस्य अर्थः यत् पिता यथा पण्डितः तथैव अयमपि पण्डितः। तर्हि व्यवहारस्तु भवत्येव। एवमेव अत्र मरुवत् जलमस्ति इत्युक्ते प्रतीयते यत् अत्र जलमस्ति। जलमस्ति चेत् केन सम्बन्धेन जलमस्ति? यतोहि तत्र तु जलाभावः वर्तते। तर्हि उच्यते स्वप्रतियोगिका भावत्व सम्बन्धेन। यत्र प्रतियोगी न भवति तत्रापि प्रतियोगी व्यवह्रियते, आपाद्यते, अनेन सम्बन्धेन व्यवह्रियते। न च अयं सम्बन्धः केवलं व्यवहारविषयः एव अपितु शास्त्रेपि अयं सम्बन्धः गृहीतः वर्तते। यथा न्यायदर्शने पूर्वपक्षव्याप्तेः निरूपणं यदा क्रियते साध्याभाववृत्तित्वम् इत्यस्य यदा परिष्कारः क्रियते परिष्कारक्रमे एव साधतावच्छेदकसम्बन्धावच्छिन्न सत्तावच्छेदकसम्बन्धेतर सम्बन्धानवच्छिन्न सहतावच्छेदक धर्मावच्छिन्न सहतावच्छेद धर्मेतर धर्मानवच्छिन्न
साधनिष्ठ प्रतियोगिता का साधनिष्ठ साध्याभावनिष्ठ प्रतियोगिता का भावाधिकरण वृत्तित्व भाव व्याप्ति इति उच्यते तदा दोषः आयाति सत्तावान जाते इत्यत्र तत्र अव्याप्यत्व संबंधेन दोषः आपादितः न्यायशास्त्रे सत्तावान जाते इत्युक्ते अव्याप्यत्व संबंध अव्याप्यत्व नाम स्वभाववृत्तित्वम् सत्तावान जाते अयम सद्धेतु वर्तते इति भवन्तः जानन्ति। ये तो इस सत्तापि द्रव्यगुणकर्मसु तिष्ठति जातिरपि तत्रैव तिष्ठति अतः उभयोः जातिगुणकर्मसु विद्यमानत्वात् अयम हेतुः जातिरूपः हेतुः सद्धेतुः वर्तते किन्तु अत्र अव्याप्तिर्भवति अव्याप्यत्वसम्बन्धेन कथं तर्हि सत्तावान जाते तत्र साध्यं साध्यभूतं साध्यम् अर्थात् साध्यभूता सत्ता साध्याभावः सत्ताभावः सत्ताभावाधिकरणं सामान्यादि ये तो ही सत्ता द्रव्यगुणकर्मसु तिष्ठति सत्ताभावः तत्र स्थातुं न शक्नोति अतः साध्याभावाधिकरणम् इत्युक्ते सत्ताभावाधिकरणं सामान्यादि तत्र जातेः वृत्तिता नास्ति अतः सत्तारूप साध्याभावाधिकरण सामान्य निरूपित वृत्तिता जातो न गता वृत्तित्वा भावः जातो गतः सत्तावान जाते ही तत्र अव्याप्यत्व संबंधे वस्तुतः सत्तावान जाते ही तत्र साध्यं साध्यभूता सत्ता साध्याभावः सत्ताभावः सत्ताभावाधिकरणं सामान्यादि तन्निरूपित वृत्तिता जातो गन्तुं न शक्नोति वृत्तित्वा भावः गच्छति अतः सद्धेतुः एव किन्तु यदा अव्याप्यत्व संबंधेन साध्याभावाधिकरणं गृह्यते अव्याप्यत्व संबंधेन तदा अत्र दोषः भवति एकवारं पुनः पश्यन्तु सत्तावान जातेः जातिरूपः हेतु सद्धेतुः किन्तु अव्याप्यत्व संबंधेन अर्थात् स्वभाववत्व संबंधेन यदा सत्ताभावाधिकरणं गृह्यते तदा पश्यन्तु भवन्तः सत्तावान जाते तत्र साध्यम् इत्युक्ते साध्यभूता सत्ता साध्याभावः सत्ताभावः सत्ताभावः स्वरूप संबंधेन द्रव्यगुणकर्मसु वर्तते किन्तु अव्याप्यत्व संबंधेन सत्ताभावः तत्रैव तिष्ठति यत्र सत्ताभावाभावः तिष्ठति अर्थात् सत्ताभावाभावः यत्र वर्तते तत्रैव सत्ताभावः स्वप्रतियोगिकाभावत्व संबंधेन स्थातुं शक्नोति तर्हि सत्ताभावाभावः सत्तास्वरूपः तथा च अव्याप्यत्व संबंधेन सत्तावान जाते तत्र अव्याप्यत्व संबंधेन सत्तारूप साध्याभावस्य अधिकरणं भवति द्रव्यगुणकर्म यतोहि अव्याप्यत्व संबंधेन साध्याभावाधिकरणं गृह्यते तर्हि सत्ताभावः तत्रैव तिष्ठति यत्र सत्ताभावाभावः तिष्ठति सत्ताभावाभावः तिष्ठति यत्र द्रव्यगुणकर्मसु तत्रैव जातिरपि तिष्ठति अतः साध्याभावाधिकरणं द्रव्यगुणकर्म तन्निरूपित वृत्तिता एव जातो गता वृत्तित्वा भावो न गतः अतः अव्याप्तिरत्र उपस्थिता भवति तद्वारणाय सातावच्छेदक संबंधेतर संबंधानवचन सातावच्छेदक संबंधावचन सातावच्छेदक धर्मेतर धर्मानवचन सातावच्छेदक धर्मावचन साध्याभाव वृत्त साध्य सामान्य प्रतियोगितावच्छेदक संबंधेन सातावच्छेदक संबंधावचन इत्यं प्रकारेण अग्रे परिष्कारः क्रियते तर्हि कथनस्यात् अयमभिप्रायात् अव्याप्यत्व संबंधः सर्वथा भूतिकारणेन नूतनः न प्रकल्पितः अपि तु शास्त्रान्तरेपि अयं सम्बन्धः व्यवहृतो वर्तते व्यवहारेपि अयं सम्बन्धः सिद्धः वर्तते तथा च शास्त्रेपि अयं सम्बन्धः व्यवहृतो दृश्यते तदा अयं सम्बन्धः अत्रापि ग्रहीतुं शक्यः यदि अयं सम्बन्धः अत्र गृह्यते तदा अनेन सम्बन्धेन अतिकारिष्यगन्ध्या पुत्रः इत्यत्रापि सम्प्रसारणं भवत्येव अस्त्येव
यतोहि सम्प्रसारणम् अस्ति इत्यस्य तात्पर्यं सम्प्रसारणं नास्ति। तथा च अवतरणस्य आशयः भवति यथा अवतरणस्य अर्थः भवति यत् अतिकार्यस्य गन्ध्या पुत्रः इत्यत्र यथा सम्प्रसारणम् अस्ति तथैव परमकार्यस्य गन्धी पुत्र इत्यत्रापि सम्प्रसारणं स्यात् इति तु वाक्यार्थः। किन्तु अभिप्रायार्थः अयम् आयाति यत् यथा अतिकार्यस्य गन्ध्या पुत्रः इत्यत्र सम्प्रसारणं नास्ति तथैव परमकार्यस्य गन्धी पुत्रः इत्यत्रापि सम्प्रसारणं न स्यात् इति। अब इदानीं परमकार्यस्य गन्धी पुत्रः इत्यत्रापि सम्प्रसारणं न स्यात् किन्तु सम्प्रसारणमत्र इष्टं वर्तते भवति। तदर्थम् एषा परिभाषा प्रवर्तते। एषा इत्युक्ते स्त्रीप्रत्ययचार्मसृजने। तथा च इतः पूर्वं भवद्भिः ज्ञातव्यं यत् भूतिकारणेव असङ्केतितं वर्तते प्रथमपक्षे यत् शङः सम्प्रसारणम् इत्यस्य अर्थद्वयं भवति। अर्थात् इदं सूत्रम् आवर्तते तथा च एकं सूत्रम् उपसर्जनविषयकं भवति, एकं सूत्रम् अनुपसर्जनविषयकं भवति। तथा च अस्याः परिभाषायाः अर्थः भवति यत् स्त्रीप्रत्ययमात्रबोधक पदघटिते शास्त्रे अनुपसर्जनस्य इति उपतिष्ठते। अथ च तत्र वाक्ये तदादिविशेषक तदन्त्यविधिर्न भवति। तदनुसारं सूत्रार्थः भवति यत् अनुपसर्जनम् अर्थात् अनुपसर्जनभूतः यः शङ् प्रत्ययः तदन्तं यत् पूर्वपदं तस्य सम्प्रसारणं स्यादिति। यतोहि तत्र तदादिविशेषक तदन्त्यविधिर्न भवति। अतः अनुपसर्जनभूतः यः शङ् प्रत्ययः तदन्तं यत् पूर्वपदं तस्य सम्प्रसारणं स्यात्। यदा एवम् अर्थः क्रियते तदा परमकार्यस्य गन्धी पुत्रः इत्यत्र प्रक्रियावाक्ये परमकार्यस्य गन्ध्या पुत्र इत्यवस्थायां परमकार्यस्य गन्ध्या घटकः शङ् अनुपसर्जनभूतः वर्तते। अतः अनुपसर्जनभूतः शङ् प्रत्ययः जातः। इदानीं तदादिविशेषक तदन्त्यविधिर्न भविष्यति। यतोहि अनुपसर्जनम् अयं प्रत्ययः। अयं प्रत्ययः यदा अनुपसर्जनं वर्तते अनुपसर्जनभूतः वर्तते तदा तदादिविशेषक तदन्त्यविधिर्न भवति। यतोहि इयं परिभाषा तत्र प्रवर्तते। प्रवृत्तौ सत्यामस्याः परिभाषायाः अर्थः भवति यत् अनुपसर्जनभूतः यः शङ् तदन्तं यत् पूर्वपदं तद्घटकः यः शङ् तस्य सम्प्रसारणं स्यात्। तदनुसारं परमकार्यस्य गन्ध्या पुत्र इत्यत्र प्रत्ययः शङ् प्रत्ययः अनुपसर्जनभूतः वर्तते। तदन्तं पूर्वपदं परमकार्यस्य गन्ध्या इत्याकारकम्। तस्य घटकः अवयवः शङ् गन्ध्या कार्यस्य गन्ध्या घटकः शङ् दृश्यमानः यकारः तदवयवः तस्य स्थाने सम्प्रसारणं तेन परमकार्यस्य गन्धी पुत्रः इति रूपं जातम्। अतिकार्यस्य गन्ध्या पुत्रः अत्र कार्यस्य गन्ध्या अतिकार्यस्य गन्ध्या पुत्रः इत्यत्र यः शङ् प्रत्ययः वर्तते सः अनुपसर्जनभूतः नास्ति, उपसर्जनं वर्तते। उपसर्जनं शङ् प्रत्ययः तत्र वर्तते। अतः उपसर्जनं यदि वर्तते तर्हि तत्र एषा परिभाषा न प्रवर्तते, अपितु तत्र पूर्वपरिभाषया तदादिविशेषक तदन्त्यविधिर्भवति। तथा च तत्र अर्थः भवति
यत् संगन्त्य तदादि रूपम यत् पूर्वपदम तद घटकः यः स्यं तस्य संप्रसारणं स्यादिति। तदनुसारम् अत्र यत् पूर्वपदं वर्तते अतिकारिशगन्ध्या इत्याकारकं तत् संगन्त्य तदादि रूपं नास्ति, तदादित्य विशिष्ट संगन्तं नास्ति। तत् यच्च तदादित्य विशिष्ट संगन्तम् अर्थात संगन्त तदादि वर्तते तत् कारिशगन्ध्या एतावन् मात्रं संगन्त तदादि वर्तते, किन्तु एतावन् मात्रं पूर्वपदं नास्ति। अतः अत्र संगन्त तदादित्वाभावात् तदादित्य विशिष्ट संगन्त पूर्वपदत्वाभावात् संप्रसारणं न जायते, तेन अतिकारिशगन्ध्या पुत्रः इति रूपं सिद्धं भवति। अत्र मने जिज्ञासा जायते यत् परमकारीशगन्धी पुत्रः इत्यत्र श्यं प्रत्ययः अनुपसर्जनभूतः वर्तते। अतिकारिशगन्ध्या पुत्रः इत्यत्र श्यं प्रत्ययः उपसर्जनभूतः वर्तते। तर्हि उपसर्जनं नाम किम्? यदि शास्त्रीयम् उपसर्जनं गृह्यते, शास्त्रीयम् इत्युक्ते समासविधायक शास्त्रे प्रथमान्तं यत् पदं भवति तद्बुद्ध्या यः अर्थः तद्वाचकं प्रक्रियावाक्घटकं यत् पदं तस्य उपसर्जनसंज्ञा भवति प्रथमानिर्दिष्टं समास उपसर्जनमिति सूत्रेण, अथवा एक विभक्ति चापूर्वनिपातित्यनेनापि सूत्रेण विग्रहवाक्ये यत् नियत विभक्तिकं भवति तस्यापि उपसर्जनसंज्ञा जायते। किन्तु तादृशम् उपसर्जनम् अत्र स्त्रीप्रत्ययस्य न सम्भवति। यदि उपसर्जनस्य लक्षणं क्रियते इतर पदार्थनिष्ठ विशेषता निरूपित प्रकारताश्रयत्वम् उपसर्जनत्वम् इति। यत् किंचित पदार्थनिष्ठ विशेषता निरूपित प्रकारताश्रयत्वम् उपसर्जनत्वम् एवं विधं लक्षणं क्रियते उपसर्जनस्य तदा परमकारीशगन्धी पुत्रः अत्रापि यः श्यं प्रत्ययः वर्तते सः उपसर्जनभूतः संजातः स्यात्। कथमिति चेत् कारिशगन्ध्या इत्युक्ते स्त्रीत्व विशिष्ट कारिशगन्ध्या पदार्थस्य बोधः भवति। कारिशगन्ध्या तत्र विशेषता कारिशगन्ध्या पदार्थे वर्तते, तत्र विशेषणं वर्तते स्त्रीत्वम्। अतः स्त्रीत्वे प्रकारता वर्तते, कारिशगन्ध्या पदार्थनिष्ठ विशेषता निरूपित प्रकारताश्रयत्वं वर्तते तस्य। तादृश प्रकारता प्रयोजकत्वात् श्यङः अत्रापि उपसर्जनत्वम् एव स्यात्। यदि उपसर्जनत्वं स्यात् तदा अनुपसर्जनत्वाभावात् पूर्वपरिभाषायाः प्रवृत्तिर्भवेत्। पूर्वपरिभाषा प्रवृत्तौ सत्यांच तदादि विशेषक तदन्त विधि स्यात्। तथा सति परमकारीशगन्ध्या इत्यस्य तदादित्य विशिष्ट संगन्त्य पूर्वपदत्वाभावात् संप्रसारणं नैव स्यादिति दोषः तदवस्थः स्यात्। अतः उच्यते यत् अत्र उपसर्जनत्वं पारिभाषिकं ग्राह्यं। तस्य उपसर्जनत्वस्य का परिभाषा, उपसर्जनस्य का परिभाषा चेदुच्यते स्वान्तसमुदाय पर्याप्त शक्ति निरूपकार्थनिष्ठ विशेषता निरूपित प्रकारता वच्छेदकता प्रयोजकत्वम् उपसर्जनत्वम् इति। अर्थात अयं भावः यत् स्वान्तसमुदायः इत्यस्य तात्पर्यं वर्तते अतिकारिशगन्ध्या पुत्रः इति वाक्यं गृह्यताम्, इति प्रयोगः गृह्यताम्। तथा च उपसर्जनस्य लक्षणं स्वीक्रियताम् स्वान्तसमुदाय पर्याप्त शक्ति निरूपकार्थनिष्ठ विशेषता निरूपित प्रकारता निरूपितावच्छेदकता प्रयोजकत्वम् उपसर्जनत्वम् इति लक्षणं स्वीक्रियताम्। अतिकारिशगन्ध्या पुत्रः इत्यत्र लक्षणसमन्वयः दृश्यताम्। अतिकारिशगन्ध्या इत्यत्र
कारिष्यगन्ध्याम् अतिक्रान्ता अतिकारिष्यगन्ध्या इति प्रयोगः। अतः अतिपदार्थ इत्युक्ते कारिष्यगन्ध्याकर्मक अतिक्रमणकर्त्री इति अर्थः वर्तते अतिकारिष्यगन्ध्या इत्यस्य। तत्र विशेष्यं वर्तते, विशेषभूतः वर्तते, विशेषभूतः पदार्थः वर्तते अतिक्रमणकर्तृरूपः पदार्थः। तत्र इत्युक्ते अतिपदार्थे अर्थात् अतिक्रमणकर्तृरूपे पदार्थे कारिष्यगन्ध्या विशेषणम्। कारिष्यगन्ध्या इत्यत्र च स्त्रीत्वं विशेषणं वर्तते। अतः मुख्यविशेषता वर्तते कारिष्यगन्ध्याकर्मकातिक्रमणकर्त्र्याम् कर्तृपदार्थे मुख्यविशेषता। तादृशविशेषता निरूपितप्रकारता कारिष्यगन्ध्या निष्ठा। तादृशप्रकारता निरूपितावच्छेदकता स्त्रीत्वे। यतोहि विशेषणं विशेषणतावच्छेदकं भवति, सामान्यतः ज्ञायते। अतः कारिष्यगन्ध्याकर्मकातिक्रमणकर्तृरूपपदार्थे प्रकारीभूते पदार्थे कारिष्यगन्ध्या इत्यत्र प्रकारः वर्तते स्त्रीत्वम्। अतः मुख्यविशेषता निरूपितप्रकारता निरूपितावच्छेदकता स्त्रीत्वे समायाता। तादृशावच्छेदकता प्रयोजकत्वं श्यङ् प्रत्ययस्य जातम्। अतः अतिकारिष्यगन्ध्या घटकः अतिकारिष्यगन्ध्या इत्यत्र दृश्यमानः यः श्यङ् वर्तते सः श्यङ् उपसर्जनभूतः जातः, उपसर्जनं वर्तते। किञ्च परमकारिष्यगन्धी पुत्रः इत्यत्र यः श्यङ् प्रत्ययः वर्तते सः उपसर्जनभूतः नास्ति। कथं पश्यन्तु। लक्षणं वर्तते उपसर्जनस्य स्वान्तसमुदाय पर्याप्तशक्ति निरूपकार्थनिष्ठ विशेषता निरूपित प्रकारता निरूपित अवच्छेदकता प्रयोजकत्वम् उपसर्जनत्वमिति। तादृशोपसर्जनत्वं परमकारिष्यगन्धी पुत्रघटकस्य श्यङः भवितुं नार्हति। कथम् एवं स्वपदेन यस्य प्रत्ययस्य उपसर्जनत्वं विवक्षितं तस्य ग्रहणं कर्तव्यं। तर्हि स्वम् अर्थात् स्वः स्यङ् प्रत्ययः। तदन्तः समुदायः स्यङन्तः समुदायः परमकारिष्यगन्ध्या इति समुदायः। तस्य समुदायस्य पर्याप्तशक्तिनिरूपकार्थः परमाभिन्नकारिष्यगन्ध्या इत्यर्थः समुदायार्थः। विशेषता परमाभिन्न कारिष्यगन्ध्या पदार्थनिष्ठा विशेषता। तन्निरूपिता प्रकारता परमनिष्ठा परमाभिन्ना या कारिष्यगन्ध्या इति। तर्हि तन्निष्ठा परमकारिष्यगन्ध्या निष्ठविशेषता निरूपितप्रकारता परमनिष्ठा तादृशप्रकारतायाः अवच्छेदकं यत् स्त्रीत्वं वर्तते तादृश स्त्रीत्वस्य तादृश्याः स्त्रीत्वनिष्ठावच्छेदकतायाः प्रयोजकत्वं टापः वर्तते परमाचासु इत्यत्र। यः श्यङ् प्रत्ययः वर्तते सः तादृशपदार्थनिष्ठ विशेषता निरूपित प्रकारता निरूपितावच्छेदकतायाः प्रयोजकः नास्ति श्यङ्। अतः उपसर्जनत्वं नायातम्, अनुपसर्जनत्वम् आयातम्। अनुपसर्जनत्वात् अत्र एषा परिभाषा प्रवर्तते। एषा इत्युक्ते स्त्रीप्रत्ययचानुपसर्जनेन इति परिभाषा प्रवर्तते। तथा च तदादिविशेषक तदन्तविधेः निषेधं करोति। तेन
संगंतम यत् पूर्वपदम उपसर्जन भूत संगंतम यत् पूर्वपदम तस् संप्रसारणम स्यात् इत्यर्थः जायते। तथा च परमकारी सुगंधी पुत्र इत्यत्र संप्रसारणम सुलभम भवति। अत्र अस्माभिः परिभाषायाः अवतरण विषये एकः पक्षः यथा स्मृति अत्र उपस्थापितः। अवतरण विषये अनेपि अनेके पक्षाः अत्र वर्तन्ते। तदन्त विधिद्वयं कृत्वापि समाधानं क्रियते। अनेके पक्षाः वर्तन्ते। इदानीम् अत्रैव किञ्चित् उच्यते, अतः कश्चन समयः अवशिष्यते इति कृत्वा अत्रैव यथा स्मृति। यतोहि पूर्वमेव मया सङ्केतितं यत् इदानीम् अत्यन्तं प्रतिकूलः कालः प्रचलति अस्माकं। किं मया उच्यते एतदपि मया न ज्ञायते। एतादृशी स्थितिः समुपस्थिता वर्तते अदृष्टवशात्। किन्तु ज्येष्ठानां परमश्रद्धेयानाम् आदेशः आसीत्, अतएव निषेधः अपि कर्तुं न शक्यते स्म। किंच येषां स्मृतौ एतत् प्रचलति इति अस्माकं गुरवः साक्षात् गुरवः वर्तन्ते, तेभ्यः अस्माभिः किञ्चित् अधीतं वर्तते। अतः एतादृशः अवसरः अस्माकं कृते सौभाग्यद्योतकः सौभाग्यविषयीभूतः इति। अतः यथा स्मृति किञ्चित् अग्रेपि उच्यते। यदि स्वांत समुदाय पर्याप्त शक्ति निरूपकार्थ निष्ठ विशेषता निरूपित प्रकारता निरूपितावच्छेदक स्थिरनिष्ठावच्छेदकता प्रयोजकत्वम उपसर्जनत्वम इति लक्षणं क्रियते। उपसर्जनस्य तदा एकः प्रयोगः प्रसिद्धः वर्तते अतिराजकुमारी। अस्य प्रयोगस्य साधुत्वं न स्यात्। अयं भावः वर्तते यत् अतिराजकुमारी इति एकः प्रयोगः भवति, अस्य साधुत्वं भवति एवं प्रकारेण यत् राज्ञः कुमारी राजकुमारी राजकुमारीम् अतिक्रान्तः अतिराजकुमारी। अत्र समासे जाते अतिराजकुमारी तत्र राजकुमारी इत्यस्य उपसर्जन संज्ञा विधीयते। एक विभक्ति चापरूप निपातित सूत्रेण उपसर्जनत्वाच्च गोस्त्रोपसर्जनस्य इति सूत्रेण अत्र ह्रस्वः भवति। तेन अतिराजकुमारी इति रूपं जायते। अतिराजकुमारी इत्यत्र राजकुमारी इत्यस्य अर्थात् स्त्रीप्रत्ययान्तस्य उपसर्जन संज्ञा भी जाता वर्तते तेन सूत्रेण। अत्र प्रश्नः अयं वर्तते यत् अस्यां परिभाषायां यादृशम् उपसर्जनत्वं विवक्षितं तादृशम् उपसर्जनत्वम् अनुपसर्जनत्वं वा अतिराजकुमारी तत्र सम्भवति न वा तर्हि विचार्यताम्। उपसर्जनस्य लक्षणं कृतं यत् स्वान्त समुदाय पर्याप्त शक्ति निरूपकार्थ निष्ठ विशेषता निरूपित प्रकारता निरूपित स्थितनिष्ठावच्छेदकता प्रयोजकत्वम् उपसर्जनस्य लक्षणमिति उक्तम्। तर्हि अतिराजकुमारी अत्र राजकुमारी कर्मकात्रिकर्मणकर्ता इत्यर्थः वर्तते अतिराजकुमारी शब्दस्य वाक्यस्य पदस्य। अर्थात राजकुमारीम् अतिक्रान्तः यः जनः स जनः अतिराजकुमारी इति उच्यते। तर्हि अतिराजकुमारी इत्यस्य अर्थः राजकुमार्याः अतिक्रमणकर्ता। तर्हि अत्र विशेषता वर्तते, मुख्य विशेषता वर्तते राजकुमारी कर्मकातिक्रमणकर्तरि। तन्निष्ठा अर्थात राजकुमारी कर्मकातिक्रमणकर्तृनिष्ठा या विशेषता तादृश विशेषता निरूपिता प्रकारता वर्तते राजकुमारी निष्ठा कुमारी निष्ठा। तस्याः प्रकारतायाः
अवच्छेदकं भवति स्त्रीत्वम्, अर्थात तादृश प्रकारता निरूपित स्त्रीत्वनिष्ठा अवच्छेदकता वर्तते। तादृश अवच्छेदकता प्रयोजकः कुमारी तत्र दृश्यमानः निप्रत्ययः वर्तते। वैसे प्रथमे तेन जाता है निप्रत्ययः स्वांत समुदाय पर्याप्त शक्ति निरूपकार्थ निष्ठ विशेषता निरूपित प्रकारता निरूपित स्थितनिष्ठावच्छेदकता प्रयोजकः संजातः। अतः एक अयम प्रयोजकः संजातः। अतः अयम प्रत्ययः राजकुमारी तत्र दृश्यमानः प्रत्ययः उपसर्जनभूतः संजातः। परिभाषा दृष्ट्या यदि उपसर्जनभूतः संजातः तदा तदादि विशेषक तदंत विधि प्राप्तः। यदि तदादि विशेषक तदंत विधि स्वीक्रियते तदा अर्थः भविष्यति, तदा अत्र ह्रस्वः भवितुं नार्हति। यतोहि गोस्त्रीरूप इत्यस्य अर्थः भविष्यति गोस्त्रीयोपसर्जनस्य इत्यस्य अर्थः लिखितः वर्तते कौमुद्याम्। उपसर्जनं यो गो शब्दः स्त्री प्रत्यान्तञ्च तदन्तस्य ह्रस्वः स्यादिति। किन्तु अत्र विचार्यतां यत् तदादि विशेषक तदंत विधिर्भविष्यति तदा अत्रापि निमंत तदादि यत् शब्द स्वरूपम तस्यैव ह्रस्वः भविष्यति। तर्हि राजकुमारी इति यत् वर्तते यस्य ह्रस्वः विधीयते तत्पदं स शब्दः स्त्री प्रत्यांत तदादि रूपः नास्ति। यतोहि निप्रत्ययः कुमार शब्दात् जातः वर्तते। अत्र प्रत्यांत तदादि वर्तते कुमारी इति शब्दस्वरूप। किंतु राजकुमारी इति यत् वर्तते इदानीं अस्तु। तर्हि अत्र दोषः अयं ह्रस्वः भवितुं नार्हति। कथम् अत्र ह्रस्वः स्यादिति? तर्हि तत्रैव परिभाषायां लिखितमस्ति यत् यस्य समुदायस्य स्त्रीप्रत्यान्तत्वं विवक्षितं तदर्थं प्रत्येव अनुपसर्जनत्वं विवक्षितमिति। एतादृशी काचित् पङ्क्तिः वर्तते। अयं भावः वर्तते यत् अतिराजकुमारी कुमारी तत्र अतिराजकुमारी पदार्थ सम्पूर्णवाक्यार्थः भवति राजकुमारी कर्मकति कर्मणकर्ता। तत्र प्रकारभूतः विशेषणभूतः यः पदार्थः विशेषणं यद् वर्तते राजकुमारी तत्र राजकुमारी तत्र हरि ओम हाँ राजकुमारी तत्र राज्ञः कुमारी राजकुमारी अर्थः वर्तते। तत्र राजकुमारी रूपः यः समुदायः तदर्थः राजसम्बन्धी कुमारी इत्याकारकः तं प्रति अर्थात समुदायार्थं यस्य समुदायस्य राजकुमारी इत्याकारस्य समुदायस्य स्त्री प्रत्यान्तत्वम् आनीयं विवक्षितं वर्तते। तर्हि राजकुमारी समुदायार्थं राजसम्बन्धी कुमारी रूपार्थं प्रति शङः अनुपसर्जनत्वम् एव वर्तते, उपसर्जनत्वं नास्ति। यतोहि राज्ञः कुमारी राजकुमारी षष्ठी तत्पुरुष समासः वर्तते। अत्र कुमारी पदार्थः मुख्यविशेष प्रधानभूतः वर्तते। अतः तादृश उपसर्जनत्वं तादृश उपसर्जनत्वं राजकुमार्याः तत्र न सम्भवति। अतः
अनुपसर्जनत्वम् आदाय अत्र एषा परिभाषा स्त्री प्रत्यक्षानुपसर्जनेति परिभाषा प्रवर्तते अतः तदादि विशेषक तदन्त विधिर्न भवति। अतः निबद्ध स्त्री प्रत्यांतं संपूर्णं शब्दस्वरूपं भवति राजकुमारी इति तस्य ह्रस्वः विधीयते इत्याकारकः विचारः कृतः वर्तते। वस्तुतः भूतिटीकायां चत्वारः पक्षाः वर्तन्ते। अब किंच इदमपि वैशिष्ट्यं वर्तते यत् अनेकत्र नागेश भट्टेन शेखरे प्रभाषण शेखरे यद् लिखितं तस्य सम्यक् खण्डनमपि भूतिटीकायां विहितं वर्तते। यथा अस्यामेव परिभाषायाम् अग्रे ग्रन्थकारेण लिखितम् अस्ति यत् शास्त्रीयम् एव उपसर्जनत्वं शास्त्रीयम् उपसर्जनत्वम् अत्र न सम्भवति इति, किन्तु तस्यापि खण्डनं दृश्यते। अर्थात् अनेकत्र सिद्धान्तानां खण्डनं क्रियते भूतिटीकायाम् एतादृशं वैशिष्ट्यं वर्तते। अनेकत्र नूतनवस्तुनः प्रतिपादनं विधीयते भूतिटीकायां, किञ्च पाण्डित्यस्य प्रकर्षः दृश्यते भूतिटीकायाम्। अनेकविधवैशिष्ट्यं वर्तते अस्याः टीकायाः इदमपि वैशिष्ट्यं वर्तते यत् कदाचित् काश्यां यावत् अस्याः टीकायाः अध्ययनं न भवति स्म तावत् सः जनः अर्थात् समानग्रन्थाध्येता वैयाकरणः न मन्यते स्म। वैयाकरणानां परीक्षा भूतिविजयाटीकयोरेव भवति स्म, किन्तु परिस्थितिः काचित् परिवर्तिता। इदानीं समयः परिवर्तनशीलः भवति। इदानीमपि अनेके काश्यां विद्वांसः नूतनाः विद्वांसः जायमानाः वर्तन्ते। अनेके विद्वांसः यदा कदा अस्माकं नयनायनम् आयान्ति दृष्ट्वा अत्यन्तं मनः प्रसीदति यत् शास्त्रीयपरम्परा लुप्ता न भविष्यति। अस्माकं कृते खेदस्य दुःखस्य च विषयः वर्तते यत् काशीं त्यक्त्वा यदा हरिद्वारम् आगतो अहं ततः आरभ्य अद्यपर्यन्तं प्रौढानां ग्रन्थानां सम्यक् अध्यापनस्य अवसरः एव न लब्धः। यदि प्रौढानां ग्रन्थानाम् अध्यापनावसरः न लभ्यते तर्हि अधीता सम्यक् अवगतापि विद्या विस्मृतिं याति, शैथिल्यं भजते। सैव स्थितिः इदानीमपि उपजायते। यतोहि यावन्तः प्रौढाः ग्रन्थाः अस्माभिरधीताः अधीयन्ते वा यदि तेषाम् अध्यापनं न भवति पुनः पुनः अभ्यासः न भवति तदा अधीताः अपि विषयाः सुतरां झटित्येव, यदि न झटिति तर्हि विलम्बेन वा किन्तु विस्मृतिम् अवश्यं ते विषयाः यान्ति। अतः इदानीं काश्याम् अनेके नवयुवानः विद्वांसः दृश्यन्ते अस्माभिः। ते सम्यक् अध्ययनं कृतवन्तः सन्ति, अद्यापि अभ्यासं कुर्वन्ति इति अस्माकं गौरवस्य विषयः। एतादृशी या श्रृङ्खला समारब्धा वर्तते पाण्ड्यमहोदयैः, अन्यैरपि विद्वद्भिः अन्याः अपि श्रृङ्खलाः समारब्धाः सन्ति। ताः सर्वाः अपि श्रृङ्खलाः शास्त्रीयपरम्परायाः पुनरुज्जीवनाय अत्यन्तं सार्थकाः भविष्यन्ति इति अस्माकं विश्वासः वर्तते। अद्य अहं खेदं प्रकटयामि यतोहि एतादृशी प्रतिकूला परिस्थितिः उत्पन्ना वर्तते यत् अत्र वक्तुमपि न शक्नोमि। पुस्तकमपि पुरतः नास्ति, अध्ययनं तु विस्मृतमिव जातं स्पर्धते। एतादृशी परिस्थितिः यत्र स्मायाता वर्तते, तथापि यथा स्मृति किञ्चिदुक्तम् ईश्वरस्य इच्छा बलीयसी भवति। अग्रे भवतां सर्वेषाम् आशीर्वादः स्यात्, विघ्नानां शान्तिर्भवेत्, पुनः अध्ययने अध्यापने च अस्माकं प्रवृत्तिर्भवेत्, अधीता विद्या पुनः जागरिता भवेत्, पुनः संस्कारः समुद्भूतः भवेत् इति कामये। अत्र मह्यम् अयम् अवसरः दत्तः श्रीपाण्डेयमहोदयैः, तदर्थं तान् प्रति धन्यवादम् अभिव्यञ्जमि। किञ्च समयः एकहोरात्मकः दत्तः आसीत्, समयः पूर्णः जातः वर्तते। परिभाषा एकाध्यापनीया आसीत्, किन्तु पुस्तकं पुरतः नास्ति। विश्वविद्यालये एव
दूरात् एव पलायमानः सन्नत्र कथमपि आगच्छन् अत्र प्राप्तः वस्मि। आगत्य पुनः अत्र युक्तः सञ्जातः, पुस्तकं पार्श्वे यदि आसीत् अभविष्यत् चेत् दृष्ट्वा किञ्चित् व्याख्यानम् अग्रेपि अवर्धिष्यत, किन्तु पुस्तकमपि नास्ति पुरतः। अतः अत्रैव वाचं विरमयिष्यामि। अत्र वदने यतोहि पुनः पुनः उच्यते, विपरीतप्रसिद्धौ मया किञ्चित् उच्यते। इदानीं मेलने सति भवन्तः सर्वं ज्ञास्यन्ति कथं, तथापि स्मृतिरायाति इति भगवत्कृपा, भवताम् आशीर्वादः। तर्हि एतादृशः पुनः अपि कदाचित् अवसरः लप्स्यते, तदा विस्तरेण पुस्तकादिकं दृष्ट्वा अथवा पुरतः संस्थाप्य कक्षाः उपस्थापयिष्यते। इदानीं क्षमामपि याचे, यतोहि भवतां सर्वेषां यादृशी अपेक्षा व्याख्यानात् आसीत्, सा अपेक्षा पूर्णा न वा इति न जाने, यतोहि मम सन्तुष्टिरेव न भवति। किं वच्मि, किं वक्तव्यम्, एतदपि सम्यक् स्फुरणं न भवति इदानीं। तर्हि कीदृशं जातमिति ईश्वरः एव जानीयात्। तथापि किञ्चित् उक्तम्। अग्रे पुनः कदाचित् समयः लप्स्यते, विपरीतपरिस्थितौ शान्तायां सत्यां, तदा सम्यक् प्रकारेण भवतां सर्वेषां निर्देशं प्राप्य कञ्चन विषयम् अधिकृत्य स्वकीयः विचारः उपस्थापयिष्यते अस्माभिः। अत्र इदानीम् अत्रैव निजां वाचं निर्व्याप्यपर्मि। सर्वेभ्यः धन्यवादः, प्रणामाश्च। त्रुटयः क्षन्तव्याः, विस्खलनम् अवश्यं भवेत्, जातं स्यादिति अनुमिनोमि, यतोहि स्थितिः इदानीं प्रतिकूला। अतः त्रुटयः क्षन्तव्याः। पुनः कदाचित् समयं प्राप्य विस्तरेण विषयः उपस्थापयिष्यते। धन्यवादः, प्रणामः।